श्रीदत्तात्रेयद्वादशनामस्तोत्रं श्रीगणेशाय नमः अस्य श्रीदत्तात्रेयद्वादशनामस्तोत्रमन्त्रस्य परमहंसऋषिः श्रीदत्तात्रेयपरमात्मा देवता अनुष्टुप्छन्दः सकलकामनासिद्ध्यर्थे जपे विनियोगः प्रथमस्तु महायोगी द्वितीयप्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च पंचमो पञ्चमोऽज्ञानविज्ञानं षष्ठस्यात् सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्र द्वादशो एकदशो एतानि द्वादश द्वादशनामा दत्तात्रेय महात्मनः मंत्र विख्यातं मंत्रजेख्या दत्तात्रेय क्षयोपस्मार कुष्ठादी तापज्वर निवारण राजद्वारे पथे घोरे संग्रामु जला गिरे गृहान्तरेरण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्री लभते धनम् अभारियो लभते भार्याम् सुखार्थी लभते सुखम् मुच्छ्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् इति श्री दत्तात्रेय द्वादश नाम स्तोत्रं सम्पूर्णं श्री दत्तात्रेय